श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ एकषष्टितमं दशकम्। ततश्च वृन्दावनतोऽपि दूरतः वदङ्गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गनाः कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्षा वनान्तरे किशोरलोकं क्षितिदं तृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रति व्यसर्जयोदीति वियाचनायताम् गतेष्वथोतेष्वभिधाय तेऽभिधां कुमारकेष्ठो दनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिम् न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् किन्न धियो हि बालकाः समाययोर्युक्तविदं हि यज्वसु चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदयद्वं गृहिणी जनाय मां दिशेयुरत्नं करुणाकुलायिमाः इति स्मितार्थं भवतेरितागताः ते दारकादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरन्धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमायुयुः विलोलपिञ्चञ्चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमत्नी स्थितं भवन्तं समलोकयन्तताः तदा च काचित् त्वदुपागमोद्यता गृहीतहस्तादयितेन यज्वन तदैव सञ्चित्य भवन्तमञ्जसा विवेश कैवल्यवहो कृतिन्यसौ अदाय भोज्याननुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोज्यतेर्गृहम् विलोक्य यज्ञाय विसर्जयन्निमाः चकर्थभर्तॄन् पिता स्वगर्हणान् विलोप्य दोषन्निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मेघदान् इति श्रीमन्नारायणीये यज्वपत्न्युद्धरणवर्णनं नाम एकषष्टितमं दशकं समाप्तं। नारायणखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।